क्लैव्यम् मास्मगमः पार्थ नैतत्त्वै उपपद्यते क्षुद्रम् हृदय दौर्बल्यम् यत्त्वोत्तिष्ठ परन्तप। హైందవీ వారి ఆధ్వర్యంలో శతశ్లోక యువగీతలోని 100 భగవద్గీత శ్లోకాలను నేర్చుకునే ప్రయత్నం చేస్తున్నాము. అందులో భాగంగా 21వ రోజు 81వ శ్లోకం నుండి 84వ శ్లోకం వరకు సాధన చేద్దాము. ఓం శ్రీకృష్ణ ब्रह्मणे नमः। ॐ श्रीकृष्ण परब्रह्मणे नमः। श्रीमद्भगवद्गीता श्रीमद्भगवद्गीता त्रिविधन्नरकस्येदम् त्रिविधन्नरकस्येदन् द्वारन्नाशनमात्मनः द्वारन्नाशनमात्मनः कामक्रोधस्तथा लोभः कामः क्रोधस्तथा लोभः तस्मादेतत्र यन्त्यजेत् तस्मादेतत्र यन्त्यजेत् त्रिविधन्नरकस्येदन् द्वारन्नाशनमात्मनः त्रिविधन्नरकस्येदन् द्वारन्नाशनमात्मनः कामः क्रोधस्तथा लोभस्तस्मादेतत् त्रयन्त्यजेत् कामः क्रोधस्तथा लोभस्तस्मादेतत्र यन्त्यजेत् त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामक्रोधस्तथा लोभस्तस्मादेतत्र यन्त्यजेत् त्रिविधं नरकस्येदं द्वारं नाशनमात्मनः कामः क्रोधस्तथा लोभस्तस्मादेतत्र यन्त्यजेत् यजन्ते सात्विका देवान् यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः यजन्ते तामसा जनाः यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः यजन्ते सात्विका देवान् यक्षरक्षांसि राजसाः प्रेतान् भूतगणांश्चान्ये यजन्ते तामसा जनाः आयुः सत्त्वबलारोग्य आयुः सत्त्वबलारोग्य सुखप्रीतिविवर्धनाः
सुखप्रीति विवर्धनाः रस्या स्निग्धा स्थिरा हृद्या आहारा सात्विक प्रियाः आयुः सत्त्वबलारोग्यसुखप्रीतिविवर्धनाः रस्या स्निग्धा स्थिरा हृद्या आहारा सात्विकप्रियाः देवद्विजगुरुप्राज्ञा पूजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरन्तप उच्यते देवद्विजगुरुप्राज्ञा पूजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरन्तप उच्यते देवद्विजगुरुप्राज्ञा पूजनं शौचमार्जवम् ब्रह्मचर्यमहिंसा च शारीरन्तप उच्यते